Hare Krishna. Today's slokas recitation from the Bhagavad Gita, chapter number 17, 1 to 18. Or now it's chapter number 17. Chapter name is The Division of Faith. Arjuna Vacha Ye Shastra Vidirmutashya Yajjate Striddhayavita Tesam Nishta Tuka Krishna Satya Maharajastvama Shri Bhagavan Vacha Triveda Vauti Shraddha Denam Sa Swabhavaja Satvike Rajasi Seva Tamasi Chetim Tamashino सत्वानुरूपा सर्वस्या श्रद्धा भवति भारत सिद्धमयं पुरुषो या यक्ष सा एव सा यजन्त सात्विका देवन्या अक्षरं सक्षसि राजसा प्रोता भूता गणाक्षन्ये यजन्ते तामसा जना अशास्त्रविहितं घोरां तप्यन्ते ये तपोजना दम्याहङ्कारसंयुक्ता कामरागाबलवितः कर्षयन्तः शरीरारतां भूतग्रामं चेतसा मां चैवान्तशरीरस्तां तान् श्रद्धासुरनिश्चयान् आहारस्वत्वपि सर्वस्या त्रिविधो भवति प्रिया यज्ञस्तप तथा दानां तेषां वेदममाशृणु आयुसत्त्वबलोरोग्यां सुखाप्रीतिविवर्धना रश्ययास्कदा स्त्रा आधारा सात्विका प्रिया कट्टम्बलम्बत्यचूडा चिट्नरोचा विदायिना आहार राजा श्रेष्ठा दुःखशोका कामया प्रदा यातयामागतारंसां पूर्ति पर्युषिता चायत उच्छिष्टस्मापि चामद्यां भोजनं तामसा प्रियम् अपलं काक्षवीव यज्ञो विदिदिष्टो या युज्यते यष्टव्यामेवेति मना समाधाना सा सात्विका अभिसान्ध्यया तु फलां धम्मार्थभिविचेवयात् युज्यते वरदा श्रेष्ठा तं यज्ञविधिराजसाम् विद्धीनं समाशिष्ट्वा मन्त्रेणं दक्षिणां श्रद्धवेतं यज्ञां तामसां परिचायते देवविद्या गुरुप्रज्ञा पूजनं शौचमार्जवं ब्रह्मचार्याहिंसा सा च शरीरं तप उच्यते नोद्वारे अङ्करं वाक्यं सत्यं प्रियतिं चायता स्वाध्यायाभ्यासनां चैवावन्मयतपा उच्यते मनाप्रसादं सौम्यत्वं मौनात्मा विनग्रह भावसंस्कृतिरिक्ते तापो मानसमुच्यते सिद्धया परया तप्तान् तपस्विति नरे आपलं काक्षविभुक्ते सात्विकं परिचायते सत्कारमना पूज्यार्थतापोदम्भेन चेवयत् क्रियाते तदेव प्रोक्तां राजसं चलमदुर्भवम् मूलग्रहेण आत्मनो यत्पीण्या क्रियते तपः पर्यसो यत् साध्यान्ता आर्ता वातात्मा समुदमोत्तमाम् दातव्यामितं यद्धनां दीयते उपकराणि देशकाले च पात्रा च दातं सात्विकं स्मृताम् या तु प्रीत्यपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिष्कृष्टां तदनं राजसं स्मृताम् आदेशकाले यद्धनं पात्रभ्यश्च दीयते असत्कृतमाज्ञातां ततं समुदोत्तमाम्
ओम ततस्थिति निर्देशो ब्रह्मणा स्त्रिविधि स्मृता ब्राह्मण स्थाने वेदे च यज्ञ च वियता पुरा तस्मादोमिच्यते आद्यत् यज्ञदाना तपाक्रिया प्रवर्तन्ते विधनोक्तां तदतं ब्रह्मवादिनाम् तदित्याम्नाभिसन्ध्यायां फलं यज्ञतपक्रिया ध्यानक्रिया च विविधा क्रियन्ते मोक्षकाङ्क्षभिः सद्भावे सद्भावे च सद्येतात् परोपजयते प्रशस्ते कर्मणि तदा स च तब्धपार्थायुज्यते यज्ञतपसि दाने च स्थितादिशि चोयते कर्म चेवा तदित्येयां साधयत्यो वा विधीयते असिद्धाया उतं दातां तपस्पतं कीर्तं चायता असिद्ध्या उच्यते पार्था न च तत्प्रतेन नो या Chapter number 18 Conclusion The perfection of renunciation Arjuna vacha संन्यासस्य महाभावो ततमिच्छामि वेदतो त्यागस्य चाइषिकेश प्रतिकेशेन शोधना श्रीभगवानुवाच कामयानं कर्मणां न्यासं संन्यासकामयो विधि सर्वकरं फलत्यागं प्रवयोस्त्वज्ञं विचरणः त्याजयं दोषवदित्येका कर्म प्रुवामनीषिणा यज्ञदाना तपा कर्म न त्यज्यामिति चापरे निश्चया शृणु मे तत्र त्यागे भरता सतां त्यागो हि पुरुषो व्यग्रां त्रिविधिं सप्त कीर्तिति यज्ञदानं तपा कर्म न त्यज्यं कर्ममेव च यज्ञदानं तपा चैव पावनानि मनुष्याणाम् एतान्यापि तु कर्माणि सङ्गं त्यक्ता फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतानुत्तमम् नियतश्यता संन्यासा कर्मणो नोपपद्यते मोहादस्य परित्यागाश्चिता मनसा परिकीर्तित दुःखमित्येव यत्कर्म कार्ये केशाभयात्यजेता सा कृत्वा राजसं त्यागां नैव त्यागा फलं लभ्यते कार्यमेत्वेव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सा त्यागा सात्विको मता नादिष्ट च कुशलं कर्म कुशलेनानुप्यजते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशया अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणां फलं भवति त्यागानि विपरीता न तु सन्न्यासिनां कुच्चिता न यदेयव्रता संख्यां त्यक्तकर्माणि शेषता यस्तु कर्मफलत्यागे सा त्यागेस्त्वभिधीयते अन्यविष्टामिश्रं च त्रिविधं कर्मणा फलं भव्यत्यागने प्रत्या न तु संन्यासन क्वचित् पच्येतानि महाभावो कर्णे निबोध मे सांख्याकृतान्त प्रक्तानि सिद्धे सर्वकर्माणि अधिष्ठानं ता कर्तुकरणं च पृथक्विदं विविधा च पृथक् चेष्टा चैव तेऽवत्र प्रपच्यमा शरीरावन्मनो बृहत् कर्म प्रावते नरा न्यायं वा विपरीतं वा पच्यते तस्येत वा तत्रैव सति कर्तारमात्मना केवलं तु यः पश्यता कृतिर्बुद्धिवान् सा पश्यति दुर्मति यस्य नाम कृतो भावो बुद्धि यस्य न लिप्यते
हत्वापि सैं लोक्ना अन्तेना निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधं कर्म चोदना करणं कर्म कर्तेति त्रिविधिं कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिदेवं गुणभेदता पृच्छ्यते गुणसंख्याने यक्षवाश्नुतनान्यपि सर्वभूतेषु येनैकं भावम् अव्ययमिच्यते अविभक्तं विभक्तेषु यज्ञज्ञानं विधि सात्विकां प्रतीकेन तु यज्ञज्ञानं नानाभावं प्रतिविधानः वेति सर्वेषु भूतेषु तज्ज्ञानं विधि राजसम् यतो कृतशदेकास्मि कार्यशतकमेतुकम् अथात्वर्थादल्पं चातमामसमुदोत्तमं नियतां सङ्गरहितां रागद्वेषतकीर्तमा अपलो प्रश्नं कर्म यतस्सात्विका काम उच्यते या तु कामेशिनो कर्म साङ्करे वा पुनः क्रियते बहुलायासां तदा जामुसो तदा उत्तमम् अबन्धं च अहिंसां नापेक्षां च पौरसां मोहादारं यते कर्म यतत्तामसमुच्यते मुक्तसङ्गो अनाहवादे दित्तसा समाविता सिद्धया सिद्धयो निरवकारा कर्तसात्विका उच्यते रागी कर्म फलं प्रोस्ता लुब्ध हिंसनात्मका आच्युते हर्ष शोकाविता कर्ता राजसा परिकीर्त्यते अयुक्ता प्रकृते स्तब्धा राटो नैकृति लोकालस विषादि दीर्घसूत्री च कर्ततामसा उच्यते बुद्धिभेदं दिते चैव गुणास्तित्विदं शृणु प्राच्यमानं शेषणा प्रकटेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्यकार्याभयाभये बन्धं मोक्षं चाया वेति बुद्धिसा पार्थ सात्विका यया धर्मा च कार्य च कार्यमेव च अतारता प्रजनाति बुद्धिसा पार्थ राजसी अधर्माधर्ममितिं या मन्यते तामसावृता सर्वतानि विपरीतानि च बुद्धिसा पार्थ तामसी धृत्याया धराया ते मना प्रेरणा इन्द्रियक्रिया योगेनाव्यभिचारिणा धृत्यसा पार्थ सात्विका यया तु धर्मकामार्था धृता धार्यते अर्जुना प्रसंगेन पलकाक्षी धृतिसा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न मुच्यते दुर्मेधां धृतिसा पार्थ तामसी सुखं त्विदानीं त्रिविधां शृणु मे भारतार्षभ अभ्यासं ते पत्रदुकन्ता च निगच्छति यथाग्रे विशदे सेवा परिणामामृतोपमः तदसुखं सात्विकं प्रोक्ताम् आत्मबुद्धे प्रसादजम् विषयेन्द्रियाणि संयोगम् अथग्रे अमृतोपमम् परिणामावे संयमा तत्सुखं राजसं विस्मृतम् यदाग्रे चानुबन्धे च सुखमोनात्मना निद्रालस्या प्रोमदत्त तथा समोद्धतम् न तदस्ति पृथिव्यां वादिविदेवेषु वा पुनः सत्त्वं प्रकृतिं ये मुक्तां यदेवे स्त्रियाभिगुणे ब्राह्मणा क्षत्रियविषां शूद्राणां च परं तपः कर्मणि प्रभक्तानि स्वभावा प्रभवे गुणे शमोदमस्तपो शौचं शान्तिराजसमेव च ज्ञानं विज्ञानं स्तवक्यं ब्रह्मकर्म स्वभावजान्
शौर्यतेजो धृतिच्छायां युद्धचापलयानयम् दानमीश्वरं भावचा चत्रं कर्म स्वभावजान् कृषि गोरक्ष वाणिज्यां वैश्यकर्मा स्वभावजान् परिचार्यात्मकां कर्म शूद्रापि स्वभावजान् स्वे स्वे कर्मणि वरता संसिद्धि लभते नरा स्वकर्मनिरतं सिद्धिं यथा विदन्ति तच्छृणु यथा प्रवृत्तिं भूतानां येन सर्वमिदं तथां स्वकर्मणा तमाप्याचर्या सिद्धिं विदन्ति मानवा श्रेया स्वधर्मो विगणो परधर्मास्त अनुष्ठितात् स्वभावनियतं कर्म कुर्वन्ना प्रोति किल्बिषम् सहजं कर्म कौन्तेय सदोऽस्मापि न त्यजेत् स्वर्वरं बाहि दोषेण धूमनगरे वा विवृता असक्ता बुद्धि सर्वथा जितात्मा विगता स्परा निष्कर्मया सिद्धिं परमं संन्यसेनाधिगच्छति सिद्धिं प्राप्ता यथा ब्रह्मा तथा प्राप्ति निबोध मे समासेनेव कौन्तेया निष्ठज्ञाने से या परा बुद्धया विशुद्धया युक्ता धृत्यात्मना निम्यं च शब्ददीनां विषयात् त्यक्त्वा रागद्वेषा विदश्य च विविशक्ते से विलागे स्वी यथा वाक्या मानसा ध्यान योग परो नित्या वैराग्यं समुपाश्रिता अहंकारा बलं दर्पं काम क्रोधा परिग्रहं विभुच्यामा निर्ममा संतो ब्रह्म भूया कल्पते ब्रह्मभूता प्रसन्नात्मा न शोचिति न कांक्षते समा सर्वभूतेषु मदभक्ति लभता पराम् भक्त्या मामभिजानन्ते यावन्या चास्मि तत्त्वता ततो मां तत्त्वतो ज्ञात्वा विशस्ते तदन्तरम् सर्वकर्मणापि यदा सदा कुर्वणो मदपाश्रया मत्प्रसादता प्रप्रोति शाश्वतं मदमव्ययम् चेतसा सर्वकर्माणि मय्या सन्न्यासमत्परा बुद्ध्योपश्रित मच्चिता सत्वं भव मच्चिता सर्वदुग्रणा मत्प्रसादात्तरस्यसि यथा चेत्त्वहङ्कारान् श्रेयसि विन्वाक्ष्यसि यदाहङ्कारमाक्ष्यता नायो तस्येति मन्यसे मिथ्ये संव्यवसायस्ते प्रकृतिस्तं नियोक्ष्यति स्वभावजेनं कौन्तेय निबन्धं स्वेन कर्मणा कर्तुमानेच्छसि यन्मोहात्करस्यसि वासोऽपि तथा ईश्वरं सर्वभूतानां हृदेषु अर्जुन तिष्ठति ब्रह्म यत् सर्वभूतानि यन्त्रणि मायया तमेव शरणं गच्छ सर्वे भावने भारत तत्प्रसादात् तत्परं शान्तिं स्थाना प्रियसि शाश्वता इति ते ज्ञानम् अज्ञातं गुहादम् अग्रतरं मया विस्मृतं तच्छेषणा यतेच्छेषि तथा कुरु सर्वगुह्यतां भूया शृणु मे परमं वचा इष्टोऽसि मे दृढमिति ततो वाक्यमितेताम् मन्मनाभव मदभक्तो माजसे माम नमस्कुरु माम वैश्या सतं यते प्रतिजाने प्रियासि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयामि मां शुचा इदं ते न तपस्काय नावकायान् कदाचन न चक्षुषुर्वे स्वे वाष्यं न च मां यो अभ्यासूयति
या इदं परं गुह्यं मदकेशाभिदास्यति भक्तिं मयि परं कृत्वा मामवेश्यास संशया नाथा तस्मात् मनुष्येषु कश्चन प्रियकृतमां भवति न च मे तस्याम् अन्या प्रियतरो भुवि अद्यासस्ते चाया इमं धर्म संवदमायो ज्ञानयज्ञानतेमष्टे मिष्यामिति मे मति श्रद्धावानं सूय च शून्ययादापि यो नरो सोऽपि मुक्तश्रद्धो लोकना पर्युता पुण्यकर्मणा कच्चिदेताच्युतपार्था त्वेकाग्रस्तचेतसा कच्चिदयाना सम्मोहा प्राणस्थिते धनञ्जय श्री अर्जुनवाच नष्टमाय स्मृतिर्लब्धा त्वप्रसादस्वानुचूयते स्थितोऽस्मि गतसन्देहे करिष्यसि वचनं तव अर्जुनवाच सञ्जय उवाच इत्थं वासुदेवस्य पार्थस्य स महात्मना संवादमिमं श्रोष्माम् अद्भुतं रोमार्चना व्यासप्रसादच्युता नेता अनुग्रहं परमं योगं योगेश्वरात् कृष्णा साक्षात् कथयता स्वयं राजन संस्मृतं संवादमिमाद्भुतं केशवार्जुनयो पुण्या इष्यामि च मुरुर्मुरुर् तच्च सस्मृतं संस्मृतं रूपात्मत्तद्भुतं नरे विस्मयो मे महाराजा स्मयं च पुनः पुनः यत्र योगेश्वरा कृष्णा यत्र पार्थो धनुर्धरा तत्र श्रीविजयभूते दुर्वो नीतिर्मतिर्ममः यत्र योगेश्वरा कृष्णा यत्र पार्थो धनुर्धरा तत्र श्रीविजयभूति दुर्वो नीतिर्मतिर्मम yatra where yoga iswara the master of mysticism Krishna Lord Krishna yatra where Partha the son of Parth Dhanurdhara the carrier of the bow and arrow tatra there Sri opulence Vijaya victory Bhuta exceptional power Burva certain niti morality mati mam my opinion whenever there is Krishna the master of all mystics whenever there is Arjun the supreme archer there will also certain be opulence victory extraordinary power and morality that is my opinion purport given by Srila Prabhupada ki jai. The Bhagavad Gita began with an inquiry of Dhritarashtra. He was hopeful of the victory of his son, assisted by great warriors like Bhishma, Drona, Karna. He was hopeful that the victory would be on his side. But after describing the scenes on the battlefield, Arjun told the king, "You are thinking of victory, but my opinion is that where Krishna and Arjun are present, there will be all good fortune." He directly confirmed that Dhritarashtra could not accept victory for his side. Victory was certain for the side of Arjun because Krishna was there. Krishna's acceptance of the post charioteer for the Arjun was an exhibition of another opulences. Krishna is full of all opulences and renunciation is one of them. There are many instances of such renunciation, for Krishna is also the master of renunciation. The fight was actually between Duryodhana and Yudhishthira. Arjun was fighting on behalf of elder brother Yudhishthira because Krishna and Arjun were on the side of Yudhishthira. Yudhishthira's victory was certain. The battle was to decide who would rule the world and Sanjay predicted that the power would be transferred to Yudhishthira. It is also predicted here
that Yudhishthir, after gaining victory in this battle, would flourish more and more because not only was the righteous and pious, but he was also a strict moralist. He never spoke a lie during his life. There are many less intelligent person who take Bhagavad Gita to be a discussion of topics between two friends on a battlefield. But Arjun or to fight, which is immoral. But the reality of the situation is clearly stated. Bhagavad Gita is the supreme instruction in morality. In the 34th verse, Man manabhav mad bhakta. One must become a devotee of a Krishna, and essence of the renunciation is to supreme if you supreme of surrender unto Krishna. Sarva dharman parityajya mamekam saranam vaja. Aham tam sarva papebhyo mokchamam sasuja. The instruction of Bhagavad Gita constitute the supreme process of religion and morality. All other process may be purifying and might lead to the process. But the last instruction of the Gita, in the last word in all morality and religion, surrender unto Krishna. This is the wording of the 18th chapter. For from Bhagavad Gita, we can understand that to realize oneself of philosophical speculation and by meditation is one process, but to full surrender unto Krishna is the highest perfection. This is the essence of the teaching of Bhagavad Gita. The path of regulative principle according to the order of social life and according to the different courses of religion may be a confidential path of knowledge, but although the ritual of religion or confidential meditation and cultivation of knowledge are still more confidential, and surrender unto Krishna's devotional service in full Krishna consciousness is the most confidential instruction. That is the sense of the 18th chapter. Another feature of Bhagavad Gita in that the actual truth is the Supreme Personality of Godhead, Krishna. The absolute truth is realized in the three features: impersonal Brahman, localized Paramatma, and ultimately the Supreme Personality of Godhead, Krishna. Perfect knowledge of the absolute truth means perfect knowledge of Krishna. If one understands Krishna, then all the departments of knowledge are part and parcel of that understanding. Krishna is transcendental, for he is always situated in his internal potency. The living entities are manifested of his energy and are divided into two classes: eternally conditioned and eternally liberated. Such living entities are innumerable, and they are considered fundamental parts of Krishna. Material energy is manifested into 24 divisions. The creation is affected by eternal time, and it is created and dissolved by external energy. This manifestation of the cosmic world repeatedly becomes visible and invisible. In Bhagavad Gita, 5 principal subject matter have been discussed: the Supreme Personality of Godhead, material nature, the living entities, eternal time, and all kinds of activities. All is department on the Supreme Personality of Godhead, Krishna. All conceptions of the absolute truth, impersonal Brahman, localized Paramatma, and any other transcendental conception exist within the category of understanding the Supreme Personality of Godhead. Although superficial, the Supreme Personality of Godhead, the living entity, material nature, and time appear to be different. Nothing is different from the Supreme, but the Supreme is always different from everything. Lord Chaitanya's philosophy is that of inconceivable oneness and difference. This system of philosophy constitutes perfect knowledge of the absolute truth. The living entity in his original position is pure spirit, is just like an atomic particle of the Supreme Spirit. Thus, Lord Krishna may be compared to the sun
and the living entities to sunshine, because the living entities are the marginal energy of Krishna. They have the tendency to be in contact either with the material energy or with the spiritual energy. In other words, the living entity is situated between the two energies of the Lord, and because it belongs to the supreme energy of the Lord, he has a particular of independence. By proper use of that independence, he comes under the direct order of Krishna. Thus, he attains his normal condition in the pleasure giving potency. Thus, in the Bhaktivedanta purport to the 18th chapter of the Srimad Bhagavad Gita, in the matter of the conclusion, the perfection of renunciation. जगत गुरु श्रील प्रभुपाद की जय.